श्रीमद्वाग्भट विरचितम् अष्टाङ्गहृदयं सूत्रस्थानम् आयुष्काम्यम् अध्यायः। श्लोकः सर्व अक्षदक्षमे देहे यूनः पुंसो जितात्मनः अमर्मगो अल्पहेत्वग्र रूपारोप अनुपद्रवः अतुल्य दुष्यदेशर्तु प्रकृतिः पादसम्पदि ग्रहेष्व अनुगुणेषु एकदोषमार्गनवसुखः। समासः सर्वौषधक्षमे सर्वौषधानि क्षमते येन तस्मिन् जितः आत्मा यैः तान् न मर्मसु गच्छति इति अमर्मग अल्पः हेत्वग्र रूपरूपः यस्य सः अल्पहेत्वग्र रूपरूपः हेतुः च अग्ररूपः च रूपः च हेत्वग्र रूपरूप उपद्रवः न अस्य अस्ति इति अनुपद्रवः अतुल्यः दुष्यदेश ऋतुप्रकृतिपादसम्पदः यस्य सः अतुल्यदोष प्रकृतिपादसम्पदिः दुष्यः च ऋतुश्च प्रकृतिश्च पादसम्पश्च दुष्यदेश ऋतुप्रकृतिपादसम्पदः पादानां सम्पदः पादसम्पदः अनुगुणेषु गुणाः अनुवर्तन्तेति अनुगुणाः तेषु एकदोषमार्गः यस्य सः सन्धिः पुंसः जितात्मनः विसर्गसन्धि अमर्गः अल्पहेत्वग्र रूपरूपः प्लस अनुपद्रवः विसर्गसन्धि ग्रहेषु अनुगुणेषु गुणसन्धि अनुगुणेषु एकदोषमार्ग गुणसन्धि एकदोषमार्गः प्लस नवः विसर्गसन्धि सन्धिः इनसाइड समासः जिता प्लस आत्मना हेतु प्लस अग्ररूप अंतर्लिंग विभक्ति वचनानि औषधं नपुंसकलिंगं प्रथमा विभक्ति एकवचनम आत्मनः नकारांत पुल्लिंगम आत्मन शब्द षष्ठी विभक्ति एकवचनम अनुपद्रव पुल्लिंग प्रथमा विभक्ति एकवचनम देह पुल्लिंगम प्रथमा विभक्ति एकवचनम अमर्ग अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम प्राकृतिः इकारांत स्त्रीलिंगम प्रथमा विभक्ति एकवचनम पादसम्पदि इकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम ग्रहेषु अनुगुणेषु एकदोषमार्गः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम गृह अकारांत पुल्लिंग सप्तमी बहुवचनम अनुगुणः अकारांत पुल्लिंग सप्तमी बहुवचनम एकदोषमार्गाः अकारांत पुल्लिंग सप्तमी बहुवचनम नवः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम सुखः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम विशेषण विशेषण अनुगुणेषु विशेष्य ग्रहेषु विशेषण नवः विशेष्य एकदोषमार्गः प्रत्ययः उपद्रव उप प्लस द्र प्लस घंज प्रत्यय पदार्थः सर्वोक्षरक्षमे कैपेबल ऑफ टॉलरेटिंग मेडिसिन्स इन बॉडी देहे बॉडी यूनः यंग पुंसः मैन जितात्मनः हैज़ रिजन ओवर हिज सेंसेस अमर्ग of body that which does not reach vital parts alpahetu for diseases not required agra rupa express in front rupah real symptoms anupadravah no complications atulya not similar dushya that which can be vitiated desha place ritu
season, prakriti, nature, graheshu, planets, anuguneshu, in support, sukah, easily, navah, new, अन्वयः सर्वोक्षदक्षमेदेः यूनः जितात्मनः पुंसः अमर्गः अल्पहेत्वग्ररूपः अनुपद्रवः अतुल्यदोषदेशर्तु प्रकृतिः पादसम्पदि अनुगुणेषु ग्रहेषु एकदोषमार्गः नवः च रोगः सुखः साध्य भवति। अर्थः disease is sukha sadhya when dusha, desha, ritu and prakriti are not identically related, when all the four padas are ideal and available, when stars are favorable, and when the disease is caused by single dosha and is manifested in a single path of disease alone. धन्यवादः।